ओम श्री परमात्मने नमः। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्यै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाव्यवासतः। युधिष्ठिरोवाच किमेकं देवतं लोके किं व्याप्येन परायणं स्तुवन्तं कं कमर्चन्तं प्रायुर्नमनाशुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जप्यन्मुच्येत जन्तु जन्म संसार बन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेव मननन्तं पुरुषोत्तमं स्तवं नाम सहस्रेण पुरुष तथत्योत्थितः। त्वमेव चारयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तवन्नमतश्चैव यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोके महेश्वरं लोकाध्यक्षं त्वन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतो भवोद्भवम्। एषं मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्ष स्तवेरन्नरः सदः। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो व्ययः पितः। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणं पापभयाप्यहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णोऽठत्कारो भूतभव्यभवत्प्रभुः भूतकृतभूतभृतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः साणुर्भूतार्धिनिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्पराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो श्रीकेशो पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुत्तष्टा स्तविष्टस्ति वीरो ध्रुवः
आग्रह शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतिस्त्रिकुबुधामं पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणः शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्धि सर्वादुरुच्यतः वृखाकपरिमेयात्मा सर्वयोगविनिः स्मृतः वसूरसुमनः सत्यः सम्मात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरः बभ्रुर्विश्वयोनिशुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः सर्वगः सर्वविशुद्धानो विक्षसेनो जनार्दनः वेदो वेदविदाङ्गो वेदाङ्गो वेदविदकविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दुष्टः चतुर्भुजः भ्राजरणभोजनं भोक्ता सह जिष्णु गदाधिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिर्जितः अतीन्द्रियः संग्रहो सर्गो धर्मात्मा नियमो यमः वेद्यो वेद्य सदा योगी वीरः मदवो मधु अतीन्द्रो महामायो महोत्सोहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृति अनिर्दिश्ये वपुः श्रीमान् मे आत्मा महाधिकृत् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्यः सर्वदिक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मनसः स्वात्ता विश्वरात्मा सुरारिः गुरुगुरुत्तमो धामः सत्यः सत्यपराक्रमः निमिखो निमिखः वाग्भिः वाचस्पतिरुदारणिः अग्रणीमाग्रणी श्रीमान् नान्यो नीता समीरणा सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अवार्तोन्वृत्तात्मा संव्रतः सममर्दनः अंहः संवत्सरो वर्हि नीलो धरणीधर सुप्रसादः प्रसन्नात्मा विश्वधग् विश्वभुक् विभु सत्कृतः सत्कृतः साधुर्जिष्णो नारायणो नरः असंख्येयो प्रयेयात्मा विशिष्टः सृष्टिकिच्छिषिः सिद्ध्यर्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृखा हि वृखहो विष्णु वृकपर्वा वृकोदरः वर्धनो वर्धमानश्च
विविक्तः श्रुतिसागरः सुभजो दुर्धरो वाग्मिः महेन्द्रो वसुदो वसुः नेकरूपो वहद्रूपं शिपिवृष्टः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धष्टाक्षरो मन्त्रः चन्द्रशुभ्राकरद्युतिः अमृता सद्भवो भानुः शशिबिन्दुः सुरेशरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदप्रभुः युगार्धिकृतयुगावर्तो नेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दितः विशिष्टो विशिष्टशिष्टेशे शिखण्डी नखो ब्रखः क्रोधः क्रोधकृतकृता विष्णुमाही महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपानिधिर्निष्ठानः प्रमतः प्रतितिष्ठतः स्कन्दः स्कन्धरो धर्यो वरदो वायुवाहन वासुदेवो बृहद्भानो रादिदेव पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिजनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभो विरन्दाक्षः पद्यगर्भः शरीरभृत् महारुद्धो वृद्धात्मः महोक्षो गरुडध्वजः अतुलः सरभो भीमः समज्ञो हवीर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरो हसः महीधरो महाभागो वेगवानमितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः स्थानः स्थानदो ध्रुवः परिद्धिः परमतस्तुष्ट पुष्टः सुवेक्षणः रामो विरामो विर्जो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रवणः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षज ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णुस्थितो विष्णु भूधर्मो यो महामखः नक्षत्रेम नक्षत्री क्षमा क्षमा समीहनः यज्ञ इज्यो महे यज्ञ क्रतुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुख सूक्षः सुघोषो सुखदा सुहत् मनोहरो जितक्रोधो वीरबाहुविदारणः स्वापनः स्वावपो व्यापी नेकात्मानेककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुभधर्मकद्धर्मी सदसत्तक्षमक्षरम्
अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गवस्तनेमिषस्त्वस्त्वं सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपितरगोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दासर्षा सत्त्वतां पतिः जीवो विनियतां साक्षी मुकुन्दो मतविक्रमः अम्भो निधिर्नन्दात्मा महोदधियसोऽन्तकः अजो महारास्वभावो जित्तामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपादक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुशेषणः कनकान्दगिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यासाङ्गोजितः कृष्णो दृढसङ्क्रणयोच्यतः वरुणो वारुणो वृक्षः पुष्पराक्षो महामनः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सह गतिसत्तमः सुधन्वा खण्डपरशो दारुणो द्रविणप्रदः दिविस्पृक् सर्वभृग्वाचो वाचस्पतिरयो निजः त्रिसामा सामगः सामः निर्वाणं भेखजं भिकक् संन्यासक्रमच्छा शान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदः श्रेष्ठा कुमुदः कुवलेशयः गोहितो गोपितर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निर्वात्मात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीक्रः श्रेयः श्रीमल्लाकतयाश्रयः स्वक्षः श्वङ्गसतानन्दो नन्दिज्योतिर्गणेश्वर विधीयात्मा विधेयात्मा सत्कीर्तिश्च न संशयः उदीर्णः सर्वतक्षिक्षुनीशः स्वास्तिस्थितः भूषयो भूषणो भूतर्विशोकः शोकनाशनः अर्चितवान् तितिकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रमुद्धो मितविक्रमः कालनेमिनिहा वीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्दिश्येव पुरविष्णो वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तवः स्तवप्रियः स्तोत्रम् स्तुतिः स्तोत्रारणप्रियः
पूर्णः पूर्यतां पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्थिरकरो वसुरेतो वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्या सद्भूति सत्यपरायणः सूरसेनो यदुश्रेष्ठः सन्निवासासुयामनुः भूता वासो वासुदेवः सर्वासुनिलयो नलः दृपः दृपतो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरक्तव्यः शतमूर्ति शताननः एकोनेकः सः का किं यत्तत्पदमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरङ्गाश्चनाङ्गदिः वीरः विषमः शून्यो धृताशीलश्चलश्चलः अमानी मानयो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृकोधुतिद्धरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकसङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहो चतुर्व्यूहा चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंग स्तुनन्तुस्तु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरो सुन्दो रत्ननाभः सुलोचनः अर्को वाजस्सनः शृङ्गी जयन्ती सर्वविजयी सुवर्णबिन्दुरभोक्षः सर्ववागीश्वेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुन्दः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित्युत्तापनः न्योग्रोधोऽम्बरोस्थाणुरान्ध्रनिखूदनः सहस्तारी सप्तजिह्वः सप्तेधा सप्तवाहनः अमूर्तिर्नघोचिन्तो भयकृदभयनाशनः अणोर्बृहत्कृत्सूलो गुणभिन्नो गुणो महान् अधृतः स्वधृतः स्वाह्यः प्राङ्गवंशो वंशवर्धनः भारभृत्कथितो योगी योगीशं सर्वकामदः आश्रमः श्रवणं सामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दम्यतां दमः अपराजितः सर्वसिंहो नियन्तां नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायण अभिप्रायप्रियोऽर्हम् प्रियकृत्कीर्तिवर्धनः विहाय स गतिर्ज्योतिः सुरुचित हृतभृक्प्रभुः रविर्विरोचनः सूर्य सवितां रविलोचनः अनन्तो हृद्भृग्भोक्ता सुखैदो नेकजोग्रजः
अनिर्विष्णु सदामर्षि लोकधिष्ठान्महद्भुतः सनात्तमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमजिर्युक्तशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्युत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्नः प्रशासनः वीरः रक्षणं सन्तो जीवनपर्युवस्थितः अनन्तरूपो अनन्तश्री जितमन्युर्भयापः चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सूर्यसुवीरो रुचिराङ्गदः जननो जन्मदा भीमो भीमपराक्रमः आधारनीलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्यस्ताचारः प्राणदः प्रवणः प्रमाणं प्राणनीलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्वस्वस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञ यज्ञांगो यज्ञवाहन यज्ञभृद यज्ञकृत यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत यज्ञ गुह्यमनमन्नाद एव च आत्मयोनिं स्वयं जातो वैखानः समगायनः देवकीनन्दनः सृष्टा क्षितीशः पापनाशनः शङ्खभृङ्गनन्दनी चक्रे साङ्गर्धन्वा गदाधरः रथङ्गपाणिर्भोक्ष्यः सर्वप्रहाणायुधः इदीनीं कीर्तिनी तस्य केशवस्य महात्मना नाम्ना सहस्रदिव्यानां मशेषं प्रकीर्तितम् य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोऽहमुत्रेह च मानवः वेदान्तको ब्रह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्ध्य शूद्रस्य सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी च अर्थमाप्नुयात् कामानावाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् यः सदोत्थ्यायः शुचिस्तगतमानसः सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रेयवाप्नोति श्रेयः प्राप्नोति मुत्तमं न भयं कञ्चिदाप्नोति वीर्यं तेजोश्च विन्दितिः भवत्यरोगो धृतिमानः बलरूपगुणान्वितः रोगातो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्यते भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यातितिरस्यासु पुरुषः पुरुषोत्तमम् स्तवं नाम सहस्रेण नित्यं भक्तिसमन्वितः
वासुदेवाश्रयो मृत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानाम् मशुभं विद्यते कचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानां श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखः शान्ति श्री धृति स्मृतिकीर्तिभिः न क्रोधो न च मार्तस्य न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे ध्योश्चन्द्रनक्षत्रां खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण वृद्धतानि महात्मनः ससुरासुरगन्धर्वः शयक्षोरगाक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्तां तेजो बलं धृति वासुदेवात्मकन्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरुचितः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेद जगन्नारायणोद्भवम् योगो ज्ञान्यं यथा साङ्ख्यं विद्या सल्पादिकर्म च विद्याशास्त्राणि विज्ञानमेतत्सर्वजनार्जनात् एको विष्णो महद्भूतं पृथग्भूतान्यकेशकः त्रेकान् व्याप्तभूतात्मा भुङ्क्तये विश्वभुग्वयः इमं स्तवन् भगवतो विष्णोर्व्यासेन कीर्तितं पठेत्यः इच्छेत् पुरुषः श्रेयः प्राप्तु सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाम्यहं भजन्ति ये पुष्पराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्रयां संहितायां वैयासिक्यामानुशाकिने पर्वणि भीमयुधिष्ठिरसंवादे श्रीविष्णो दिव्यसहस्रनामस्तोत्रम्